अचिन्त्या व्यक्तरूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् ब्रह्म तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम जय जय राम। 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 श्री राम जय राम सीता राम। श्री राम जय राम जय हनुमान। श्रीयावर रामचंद्र भगवान की जय। नमो नमः मित्राणि सदेभ्यो नमो नमः। अयि भो मित्राणि अद्य सूर्य सिद्धान्तस्य स्पष्टाधिकारे अस्माभिः पठ्यते। सूर्य सिद्धान्तस्य स्पष्टाधिकारे ह्यस्तनदिने अस्माभिः मध्यम परिधि विज्ञाय मध्यम परिधि द्वारा कथम मंदफल ज्ञानम भवेत् तत्संबंधित किंचित् अधीतम्। अद्य पुनः तस्मिन् विषये एव। तर्हि मंदफलस्य ज्ञानं कथं भवेत् तद् सूत्रद्वारा अस्माभिः अधीतम्। परन्तु गणित प्रक्रिया द्वारा कथं मंदफलस्य साधनं भवति, सा प्रक्रिया कथं चाल्यते, तत्संबंधित यत्किमपि अस्ति तत् सर्वमेव अत्र अधीतव्यं वर्तते। अतः अत्र अस्तु आगच्छामः, पश्यामः तावत् कथं मंदफल शीघ्रफलयोः साधनं भवति तत्संबन्धि चर्चा कुर्मः। अत्र अयि भो मित्राणि अत्र किम् अस्ति, किम् अस्ति, किम् नास्ति तद्विषये सर्वादौ अद्य यथा भुजज्यायाः यथा स्पष्टा परिधि ज्ञानाय यत् अस्माभिः करणीयं तत्र सर्वादौ ओज युग्मान्तरं क्रियते। ओज नाम विषम, युग्म नाम सम। युग्मानां समयोः युग्मः कः? द्वितीय पादे चतुर्थे पादे च तस्य संज्ञा भवति युग्म इति। एवमेव तृतीय चतुर्थयोः प्रथमे तृतीये च पादे तस्य नाम ग्रहणं पृथक्तया क्रियते। एवमेव यथा प्रथमे तृतीये पादे च गणना भवति तद्वतेव द्वितीये चतुर्थे पादे अपि गणना प्रायः तद्वतेव भवति। तत्र नास्ति विपत्तिपत्ति। परन्तु अत्र किम् आवश्यकम्, एतस्य सम्यक् ज्ञानाय किं महत्वपूर्णं तत्संबन्धित आवश्यकं वर्तते एतेषां विषयाणाम् अध्ययनं। यत् परिधि का मध्यमा परिधि वा भवतु, स्पष्टा परिधि वा भवतु, तस्य सम्यक् ज्ञानं कथं भवति तत्संबन्धित अत्र उपस्थापनं भवति।
अयि भो मित्राणि, तर्हि परिधि नाम त्रिज्यायाः आधारेण, त्रिज्या यत्र अस्ति तस्य आधारेण परितः या धी क्रियते, धी नाम रेखा, तिरश्चीन रेखा, वक्राकारा रेखा यदा क्रियते सा वृत्तत्वेन अस्माकं सम्मुखे आगच्छति, तस्य नाम भवति परिधि। परिधि यथा वृत्तं भवति, वृत्तस्य सर्वत्र एव बाउंडरी या वर्तते, बाउंडरी सीमा या वर्तते, तत्र सीमायां यथा यथा गमनम् अस्ति तथा तथा तस्य आधारेण सम्यक् ज्ञानम् अस्माभिः क्रियते। यथा यथा रेखा वर्तते तथा तथा तत्सम्बन्धित तत्सम्बन्धित समीचीनं ज्ञानम् अत्र अस्माभिः प्राप्यते। तत्र पश्यन्तु, अत्र किम् अस्ति, कथं ज्ञायते, पश्यन्तु एकवारम्। पश्यन्तु मित्राणि, अत्र पश्यन्तु, अत्र पश्यन्तु मित्राणि, अत्र मया षड्वृत्तानि कृतानि। प्रथमं वृत्तं यथा अस्ति तत्र किं, तत्र चत्वारः पादाः, प्रथम पादे ग्रहस्य स्थितिः, एवमेव द्वितीये उपरि एव ततः दक्षिणे भागे भवति द्वितीय पादे ग्रहस्य स्थितिः, एवमेव अधः मध्यपङ्क्तौ आदिमं वृत्तं वर्तते, तत्र मध्यम ग्रह तृतीय पादे वर्तते, एवमेव चतुर्थे पादे तस्य स्थितिः। चतुर्षु पादेषु यदि ग्रहस्य स्थितिः स्यात् तदा गणना कथं कर्तव्या इत्यस्य समाधानम् अत्र उपस्थापितम्। अत्र पंचमे वृत्ते किम् उपस्थापितं, पंचमे वृत्ते उपस्थापितं यत् अत्र पूर्णज्यायाः उपस्थापनं कृतं। यत्र उपरि अपि एका रेखा, क्षैतिज रूपात्मकम रेखा, लेफ्ट से राइट जो लाइन लगी है उसी ही क्षितिज रेखा कहा है। सा रेखा वर्तते क्षैतिज रेखा, हॉरिजॉन्टल लाइन, उपरि अपि स्थापितम्, अधः अपि स्थापितम्। सा रेखा पूर्णज्या रूपेण अस्ति, यस्य गमनं प्रथमे चतुर्थे च पादे, द्वितीय तृतीय च पादे तस्य गमनं भवति। अतः सा रेखा अत्र उपस्थापिता। तस्यां रेखायां यद् यद् अस्ति यद् यद् नास्ति तद् ज्या अस्ति, परन्तु अत्र पूर्णज्या अस्ति। वस्तुतः ज्या अस्ति परन्तु ज्या एव अत्र नास्ति, अत्र पूर्णज्या अस्ति। पूर्णस्य ज्या, पूर्णज्या, पूर्ण किमर्थं, यतोहि यथा धनुषः वर्तते, धनुषि या प्रत्यञ्जा वर्तते सा वामतः दक्षिण भागे निबद्धनं यथा क्रियते, तदा सा सा प्रत्यञ्चा सा रेखा, सा तस्यैव नाम भवति ऋजु गुण सिंजिनी प्रत्यञ्जा, एते समानार्थक शब्दाः। तत्र अत्र मया सिंजिनी स्थापिता, परन्तु ज्योतिषशास्त्रे पूर्णज्यायाः ग्रहणं न क्रियते। केवल
प्रथमपादात् चतुर्थे पादे या रेखा अस्ति तस्य रेखायाः यदि गणना कर्तव्यं वर्तते तदा केवल प्रथम पादे एव यथा अस्ति रेखा तस्यैव ज्ञानम् अस्माभिः क्रियते। यथा चतुर्थे पादे एव या रेखा वर्तते तस्यैव अध्ययनं क्रियते। द्वितीय तृतीय पादे वा यथा रेखा अस्ति तदा द्वितीय पादे या रेखा वर्तते तस्यैव अध्ययनं क्रियते। तृतीय पादे या रेखा वर्तते तस्यैव अध्ययनं क्रियते। न तु प्रथम पादात् चतुर्थ पादं यावत् या रेखा भवति सर्वस्य रेखायाः अध्ययनम् अत्र न क्रियते। वस्तुतः क्रियते परंतु पृथक पृथक्तया क्रियते। प्रथम पादे या रेखा तस्य गणना पृथक, चतुर्थे पादे या रेखा तस्य गणना पृथक्तया क्रियते। एवमेव द्वितीय पादे या रेखा वर्तते तस्य अध्ययनं पृथक्तया, तृतीय पादे या रेखा भवति तस्य अध्ययनं पृथक्तया क्रियते। अनयोः मेलनं यदि क्रियते चेत् तदा पूर्णज्यायाः मानमपि आगतम्। अन्यथा ज्या अत्र ज्या यथा स्वीकृतं ज्या साने साइन इति आंग्लभाषायां तस्य कृते शब्दः अस्ति साइन SIN। त्रिकोणमिति केचन वदन्ति पाइथागोरस् प्रमेये वर्तते। त्रिकोणमितेः जनकः कदाचित् पाश्चात्याः एव, परन्तु सूर्यसिद्धान्त यावत् प्राचीनतमं ग्रन्थं वर्तते सतयुगस्य अन्ते एतस्य निर्माणं जातम्। सूर्य सिद्धांत यथा मयासुरस्य तपसा यदा मयासुरेण प्राप्तः तत्र महता परिश्रमेण एतस्य सूर्यस्य ज्ञानं तत्र प्राप्तं। तत्र 1,25,100 65,000 सहस्रोत्तरम् 1,20,00,000 21,65,125 वर्षेभ्यः प्राक् सूर्य सिद्धान्तस्य उद्बोधनं भगवता सूर्येण कृतम्। एकवारं संख्या पुनः लिखतु, टिप्पणी पुस्तिकायां लेखनीयम्। 21,65,125 एतावत् संख्यावत् एतेभ्यः वर्षेभ्यः प्राक् मयासुरेण भगवान् सूर्यस्य तपस्या कृता। तेन यद् ज्ञानं प्राप्तं तद् ज्ञानं सूर्य सिद्धान्तरूपेण अस्माकं सम्मुखे सर्वेषां सम्मुखे वर्तते। तेन ग्रहाणां स्पष्टीकरण प्रक्रिया भूगोलस्य ज्ञानं, तर्हि आकाशे यत्किमपि अस्ति पिण्डत्वेन तस्य सम्यक् ज्ञानं अनेन सूर्य सिद्धान्तेन अस्माभिः क्रियते। अयि भो मित्राणि, अत्र सूर्य सिद्धान्ते सर्वे विषयाः व्यवहारिकाः एव, परन्तु ये अधियान आत्मा यस्मिन् सः आध्यात्म रूपेण ये पठन्ति, आध्यात्म शब्दस्य प्रायः अर्थः संकुचितार्थः सर्वे गृह्णन्ति स अर्थः भवति संकुचितार्थः तस्य भवति देवानाम् उपासना इत्यादि केवल। परन्तु आध्यात्म शब्दस्य अर्थः भवति अधियान्यात्म आत्म यस्मिन् सः स अध्यात्मः। यत्र अस्माकं आत्मा यत्र गच्छति, अरे भैया जिस चीज पे अपनी आत्मा लगा दोगे वहां सिद्धि कैसे नहीं होगी? प्रश्न इस बात का है। सिद्धि भवत्येव। आत्म साक्षात्कारेण कस्य विषयस्य ज्ञानं न भवति। समेषाम् अर्थात् समेषां विषयाणां ज्ञानम् आत्मज्ञानेनैव भवति। अतः अहं ब्रह्मास्मि इति उपनिषदानां पंक्ति, वेदानां श्रुतीनां तद्वाक्यं वर्तते। अतः अयि भो मित्राणि, अत्र एतेभ्यः 1,65,65,100 वर्षेभ्यः प्राक् 100 वर्षेभ्यः प्राक् भगवता सूर्येण एतस्य ज्ञानं तत्र अस्माकं कृते मयासुरस्य कृते प्रबोधितं। सूर्यांश पुरुषत्वेन तस्य ज्ञानं तत्रापि
इतोपि तत्र प्रतिपादनं जातं। युगे युगे महर्षीणां स्वमेव सूर्येण तस्य ज्ञानम्, एतस्य सूर्यसिद्धान्तस्य ज्ञानम् उक्तं प्रभो। तत् परन्तु अत्र मयासुरः तत्र सूर्यं पृच्छति। सूर्यः वदति, न मे तेजसः कश्चित् आख्यातो नास्ति मे क्षणः, मदंश पुरुषोऽयं ते निशेषं कथयिष्यति, मम तेजः कोऽपि सहितुं न शक्यते। अतः मम तेजः अधिकः, न न हि मम पार्श्वे कालः, यतो हि मम दायित्वं वर्तते अहोरात्रे संचरणस्य दायित्वं मम उपरि वर्तते। यदि अहं संचरणं न करोमि तदा संपूर्ण संसारस्य गति तत्रैव स्थिरं भवति, संसारस्य अग्रे चलनं न भवति। अतः सूर्यस्य दायित्वं वर्तते 24 रात्रात्मके काले संचरणस्य, परन्तु एकस्मिन् अहोरात्रे एव तस्य संचरणं भवेत् तथा नास्ति। सर्वदा एव यदा सृष्टिः आरब्धा, यदा सृष्टेः समाप्तिर्भवति तावत्पर्यन्तं सूर्यस्य संचरणं भवति एव। सूर्यः कदापि सृष्टेः नियमान् न उल्लङ्घयति। कुत्रचित् उल्लङ्घ्य अस्ति इति अस्माभिः अनुभूयमानमस्ति। तत्रापि सृष्टेः कुत्रचित् संसृष्टेः कुत्रचित् संकेतः अस्माकं कृते अस्ति। वस्तुतः 21,65,125 वर्षेभ्यः प्राक्, बिफोर सेंचुरी, एतस्य सम्यक् ज्ञानम् अत्र अस्माभिः अधीतम्। अतः सिद्धान्ते भगवता सूर्येण प्रबोधितं सूर्यांश पुरुषं, सः सूर्यांश पुरुषः अस्मान् मयासुरं प्रबोधितः। तेन प्रबोधनेन यथा मयासुरः गृहीत ज्ञानं मयासुरेण यद् गृहीत ज्ञानम् आसीत् तस्य उपस्थापनम् अस्माकं कृते तत्र प्रदत्तं। तदेव ज्ञानं भवति सूर्य सिद्धांत रूपेण। ये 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 सन्यासिनः तत्र आसन्, ये जिज्ञासवः तत्र आसन्, ये ज्योतिषस्य रहस्यं किम् अस्ति, किम् अत्र परमं भवति, किम् अत्र पुण्यमयी भवति, किम् अत्र ग्रहाणां गति कारणं भवति, तेषां प्रश्नानां समाधानाय ये जिज्ञासवः वर्तन्ते तेषां कृते अत्र सम्यक्तया अंशपुरुषेण सूर्यांशपुरुषेण प्रबोधितं। तद् अस्माकं कृते अपि उपकाराय भवति। अतः अत्र एतेभ्यः वर्षेभ्यः प्राक्, अरे भाई पाइथागोरस प्रमेय का सीमा ही क्या है, यहाँ त्रिकोणमिति उपस्थापित कर दी है। यदि हम मान ले कि युगे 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 महर्षि राम स्वमेव विवस्वता, यदि हम इसको भूल भी जाएं तो भी मयासुर को तो 21,65,100 वर्ष 125 वर्ष पहले दे ही दिया इस ज्ञान को। इस ज्ञान को मयासुर को इस ज्ञान को दे ही दिया। इसीलिए यह ज्ञान बहुत महत्वपूर्ण है, इस ज्ञान को हमको जानना है। मुझे लगता है यह बात निश्चित रूप से स्पष्ट हो रही होगी कि सूर्य भगवान मयासुर को जो ज्ञान दे रहे हैं वह सामान्य ज्ञान नहीं है, और वह एक इतना दिव्य ज्ञान है जिस ज्ञान को जानने के बाद व्यक्ति दिव्य शक्तियों से
युक्त हो जाता है। निसंदेह इसमें कोई शक नहीं है। प्रकृति के बहुत सारे नियम उस पर लागू होना बंद हो जाते हैं। वह साक्षात प्रकृति रूप हो जाता है। उसकी इच्छाओं से प्रकृति चलने लगती है, ऐसा बहुत बार वह महसूस करता है। परंतु प्रकृति के नियमों का पालन वह व्यक्ति कर सके, इसीलिए प्रकृति उसको बहुत बार संकेत करती रहती है। उन संकेतों के द्वारा वह उसका पालन करता है। भगवान श्री राम, भगवान श्री कृष्ण भी इस धरती पर जब आए तो इन पांच पंच महाभूतों से युक्त हुए, और उन पांच पंच महाभूतों से युक्त होकर इस सृष्टि में, इस भूमि पर उन्होंने अपने दायित्वों का निर्वहन किया। और दायित्वों का निर्वहन करने के साथ साथ उन्होंने उन विषयों को समाज के कल्याण के लिए, लोक संग्रह के लिए हम तक पहुंचाया। उन्होंने जो लीलाएं की, जो हमारे लिए प्रेरक प्रेरक दृष्टांत प्रस्तुत किए, जो आज भी हम तक हमारे मानस पटल पर अंकित हैं। और वह कदाचित उसे बहुत कहने की आवश्यकता नहीं। भारत में पैदा हुआ, भारतीय संस्कृति से जुड़ा हुआ कौन ऐसा व्यक्ति है जो भगवान श्री राम और भगवान श्री कृष्ण को नहीं जानता। परंतु उन्हें भी कष्ट हुआ। श्री राम भी रोए विरह में सीता की, और वह भी कष्ट में रहे। उन्होंने भी वानरों से सहयोग मांगा। उन्होंने उन सभी नियमों का पालन किया जो भूमि पर रहते हुए एक एक जन सामान्य को करना होता है। तो भगवान भगवान तभी है जब वह धरती के नियमों का उल्लंघन ना करे। यदि वह धरती के नियमों का उल्लंघन करता है, प्रकृति के नियमों को छेड़छाड़ करता है, तो निश्चित रूप से वह अन्याय ही करेगा, उल्लंघन ही करेगा। इसीलिए उल्लंघन हमको लग सकता है। जयद्रथ के वध के समय में उस समय के लिए सूर्य भगवान को ढक लिया गया था। वस्तुतः ढकना का मतलब ग्रहण भी है, और उल्का उल्का पिंड आदि के द्वारा ढकना भी ढकना है। तो वह तो प्रकृति का एक हिस्सा है। अरे, एक बार किसी ने कहा, सूर्य हूं मैं, इस धरती पर प्रकाश दे जाऊंगा और इस अंधेरे को मैं मिटा जाऊंगा। वाद विवाद प्रतिस्पर्धा थी हमारी, और मैं वह वाद में कह रही थी, मैं प्रतिवादी था। तो उन्होंने सूर्य की बहुत अपने आप को सूर्य सिद्ध किया। तो मैंने भी फिर कहा, बादल हूं मैं, कुछ बूंदों को छोड़ जाऊंगा। बादल हूं मैं, कुछ बूंदों को छोड़ जाऊंगा। यदि छट भी गया तो सूरज को छिपा जाऊंगा। तो बादल का भी वह सामर्थ्य है कि सूरज को ढक सकता है। तो ऐसा नहीं, परंतु इसका मतलब यह नहीं कि बादल का ही सामर्थ्य है। वह भी, भगवान सूर्य भी प्रकृति के उन सभी नियमों का पालन करते हैं जैसे श्री राम ने पालन किया, श्री कृष्ण ने पालन किया। इसीलिए उल्का पिंड इत्यादि के द्वारा प्रभावित होते हैं, और धरती पर अनेकों प्रकार के शुभाशुभ फल हमको देते हैं। तो अनेन किं ज्ञायते, अनेन अस्माभिः ज्ञायते यत भूमौ ये कोपि आगच्छन्ति ते देवाः भवन्तु वा सामान्य जना भवन्तु वा दैवी शक्ति युक्तः मानवः भवतु, तेषां सर्वेषां कृते भूमेः नियमः तु समानः एव। अतः ये अनुपालयन्ति ते प्रकृतेः संरक्षणे तेषां भूमिका भवति। ये तम न अनुपालयन्ति तेषां कृते पृथक् स्थितिः वर्तते। रिपुदमन जी, यथा यथा अस्माभिः किमपि किमपि उच्यते तद शास्त्रं मतानुसारेण एव वक्तव्यं। यथा रवि वामा राजू महोदयाः आचार्याः यथा वदन्ति, शास्त्रस्य अनुपालनं कटिबद्धरूपेण कर्तव्यम्। तद अस्माकं दायित्वं वर्तते। यतो हि मनीषिभिः बहु अनुभवेन तद लिखितम्। यथा प्रभावः ग्रहाणां स्थिति द्वारा, युति द्वारा, दृष्टि द्वारा प्रभावः ग्रहाणां भूमौ भवति, तेषां प्रभावानां
सर्वेषां प्रभावानां प्रभावः भूमौ भवत्येव। अतः शास्त्रनिबद्धमेव वक्तव्यं। मम मनसि यथा गच्छति तदेव भविष्यति। तदतु अरे भैया, मदांध लोग ऐसा करते हैं, मदांध लोग, अहंकारी लोग ऐसा करते हैं। मैं कहता हूँ इदमित्थम तद वक्तुम न शक् शास्त्रे यद लिखितं वदामीरेण एतद् लिखितं तद् भवत्येव। तत्तदपि कुत्रचित् संदेहः अस्ति चेत् तदा तस्य परिमार्जनं भवेत्। वराहमिहिरमपि वदति अहम भूमौ अस्मि। 505 में वराहमिहिर पैदा हुए, 587 में गए, और सौभाग्य से मैं वराहमिहिर की जन्म स्थली से संबंध रखता हूँ। इसीलिए इसीलिए मैंने अपने YouTube चैनल का नाम भी वराहमिहिर कुलम, ज्योतिष वर्तिका वराहमिहिर कुलम। किसी ने पूछा, मैं कह देता हूँ, ज्योतिष तो हम सब ज्योतिष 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 के उपासक हैं। वर्तिका मेरी सहधर्मिणी का नाम है। और वाह वाह। वराहमिहिर कुल कैथल में रहने वाला हूँ, इसीलिए वराहमिहिर कुल हुआ हमारा। तो मैं इसीलिए हम सूर्य सिद्धांत के आधार पर उन विषयों को जानने का प्रयास करते हैं और वराहमिहिर की सोच के साथ आगे बढ़ते हैं कि सूर्य सिद्धांते लिखितम तद इदमित्थमस्ति तथा तथापि नास्ति। यदि कुत्रचित् संदेहः अस्ति तस्य परिमार्जनं भवेत्, तस्य सम्यक्तया अध्ययनं भवेत्। ये कोऽपि सन्ति सर्वे सर्वं न जानन्ति। यदि सर्वं जानन्ति चेत् सूर्य सिद्धान्तस्य केवल 21 टीकाः, भाष्यः वा प्रतिपदार्थ विवेचना तत्र अस्माकं सम्मुखे अस्ति। तदा 21 टीका यस्य ग्रन्थस्य भवन्ति तस्य सामर्थ्यं किं, तस्य उपयोगिता का, तस्य कृते अधिकं न विवेचनीयम्। अयि भवमित्राणि 21,65,125 एतावत् कालं भवति। एतेभ्यः वर्षेभ्यः प्राक् एव सूर्य सिद्धान्तस्य ज्ञानं भगवता सूर्येण मया सुरं प्रति प्रदत्तं। तद् ज्ञानं कथं भवति, तस्य आलोढनम् अस्माभिः यत्र कुत्रापि प्रायः क्रियते एव। तस्य चमत्कारः अस्माभिः प्रायः क्रियते एव। तर्हि इतोपि विशेषा सूचना लेखनीया टिप्पणी पुस्तिकायां 21,63,179 2163,179 एतद् बीसी भवति। बीसी बिफोर सेंचुरी, क्रिस्ट, बिफोर द क्रिस्ट बिफोर द सेंचुरी, बिफोर क्रिस्ट महोदय। बिफोर क्रिस्ट। तर्हि तावद् वर्षेभ्यः प्राक् एव तस्य गणना कर्तव्या। इतोपि ये बिफोर क्रिस्ट नहीं हुआ, बिफोर शक लिखतु। बिफोर क्रिस्ट नास्ति, बिफोर शक से पहले जी, बिफोर शकम। हाँ, बिफोर शक। अत्र अनेन किं ज्ञायते, अनेन सूर्य सिद्धान्तस्य आधारेण ये विषयाः उपस्थापिताः, तेषु विषयेषु प्रथमे द्वितीये तृतीये चतुर्थे च पादे कथं पूर्णज्यायाः ज्ञानं, कथं ज्यायाः ज्ञानं, कथम उत्कर्मज्यायाः ज्ञानं भवति, तत्सम्बन्धी उपस्थापनम् अत्र अस्माभिः अधीतं, तस्य ज्ञानम् अत्र अस्माभिः प्राप्तम्। अत्र अद्य यथा मध्यपरिधि यथा उक्ता, तस्य आधारेण कथं स्पष्टा परिधि अस्माभिः ज्ञायते, तत्सम्बन्धी चर्चा अत्र अद्य अस्माभिः करणीयम्। अत्र एकवारं पश्यामः। सर्वादौ सूर्य सिद्धान्ते
ये विषयाः अनुपालनीयाः ते शास्त्रे यद् लिखितं तद् तथैव गृहीतव्यम्। यदि कुत्रचित् त्रुटिः अस्ति चेत् तदा तस्य समाधानमपि भगवता सूर्येण एव दीयते। अत्र पश्यामः सूर्यादिग्रहाणां मंदपरिध्यंशाः। समपादे विषमपादे प्रथमे तृतीये सूर्यादारभ्य सूर्य चंद्रः भौमः बुधः जीवः शुक्रः शनि। स्पष्टतया दृश्यते न वा? बिल्कुल साफ। अत्र सूर्यस्य समपदान्तेः अंशः वर्तते 14 अंशाः, चन्द्रस्य 32 अंशाः, भौमस्य 75 अंशाः, बुधस्य 30 अंशाः, जीवस्य 33 अंशाः, शुक्रस्य 12 अंशाः, शनेः 49 अंशाः। एते अंशाः भवन्ति समपदान्ते सूर्यादिग्रहाणां मंदपरिध्यंशाः। समपदान्ते सूर्यादिग्रहाणां मंदपरिध्यंशाः वर्तन्ते एते। विषमपदान्ते अपि तत्र मानम् उपदिष्टं 13 अंशाः 40 कलामिताः। एवमेव चन्द्रस्य अपि 31 अंशाः 40 कलाः। अत्र अनयोः मध्ये अन्तरं भवति 20 कलायाः अन्तरं कर्तव्यम्। अन्तरं किमर्थं? यतोहि तत्रैव लिखितम् ओज युग्मान्तरम्, ओज युग्मान्तरम्, ओज युग्म अन्तरम्। अत्र ध्यानेन पश्यन्तु मित्राणि, अत्र किमस्ति? 20 कलायाः अन्तमस्ति। समपदान्ते 14 अंशाः, विषमपदान्ते 13 अंशाः 40 कला। अन्योः मध्ये 20 कलायाः अन्तरमस्ति। तद् अन्तरं वर्तते ओज युग्म, गकारः अत्र अस्ति, ओज युग्म अन्तरं 20 कला। अत्रापि तावदेव भवति मानं 20 कला। अत्र मानं वर्तते विषमपदान्ते भौमस्य मंदपरिध्यंशाः भवन्ति 270। अत्र अंशाः, अत्र 3 अंशाः अत्र भवन्ति। एवमेव बुधस्य अपि अंशाः, बुधस्य अंशाः भवन्ति 28 अंशाः। तत्र अत्र अंशद्वयम् अत्र अन्तरत्वेन अत्र अस्ति। एवमेव समपदान्ते जीवस्य 33 अंशाः, विषमपदान्ते 32 अंशाः अत्र भवन्ति। अत्र अंशेकस्य अन्तरम् अस्ति। एवमेव शुक्रस्य ये अंशाः भवन्ति ते अंशाः समपदान्ते 12 अंशाः, विषमपदान्ते 11 अंशाः। 11 अंश।
अत्रापि अंशेकस्य अन्तरमस्ति। एवमेव Yes. शनिग्रहस्य यथा अंशाः निर्धारिता समपदान्ते तद् ऊनपञ्चाशत्, अत्र 48 अंशाः एतस्य शनिग्रहस्य कृते अस्ति। अतः अत्रापि एक अंशस्य अन्तरम्। अत्र पश्यन्तु, अत्र जीव शुक्र शनि ग्रहाणां किम् ओज युग्मांतर एक अंशात्मकम् प्रत्येकस्य। अत्र अनयोः अपि मेलनं जातम्। सूर्यचन्द्रयोः ओज युग्मान्तरं किम्? विंशतिकलात्मकम्। विंशतिकलात्मकम् सूर्यस्य चन्द्रस्य अनयोः समानमेव भवतः। दीपोदमनजी दृश्यते न वा? भौमस्य तदीय अंशाः, एवमेव बुधस्य तदीयः अंशाः। अत्र ओज युग्मान्तरं भवति चंद्र सूर्ययोः मध्ये 20 कलायाः अन्तरं भवति। ओज युग्म पदान्ते परिधिमानयोः अन्तरम्। भौमस्य समपदान्ते विषमपदान्ते च यथा मानम् अस्ति तयोः अन्तरं भवति तदीयानाम् अंशानाम् अन्तरम्। एवमेव बुधस्य अपि 38 अंशाः, 28 अंशाः अत्र अंशद्वयम् अन्तरं भवति। 33 अंशाः, 32 अंशाः अनयोः मध्ये अंशेकस्य अन्तरम्। एवमेव अत्रापि एकंशस्य, अत्रापि एकंशस्य। अत्र ध्यातव्यं केवल स्मरणाय चन्द्र सूर्ययोः मध्ये अन्तरं समानौ भवतः। अत्र जीव शुक्र शनि एतेषां तदीयानाम् अन्तरम् एक अंशस्य एव अन्तरं भवति। ओज युग्म पदान्ते मन्दपरिध्यंशानाम् अन्तरम्। अनेन किं प्राप्तम्? ओज युग्मान्तरं प्राप्तम्। ओज युग्मान्तरं प्राप्तम् ओजयोः। एवमेव सूर्यादिग्रहाणां शीघ्रपरिध्यंशा अपि ज्ञातव्या। शीघ्रपरिध्यंशाः कथं भवन्ति? अत्र पश्यन्तु। अत्रापि द्वितीये चतुर्थे समपादे समपदान्ते। दीपोदमन जी, यदि कुत्रचित् स्पष्टतया न दृश्यते चेत् तदा वक्तव्यम्। यतोहि अत्र समपदान्ते मानं किमस्ति, समपदान्ते विषमपदाने पदान्ते मानं किमस्ति, तस्य ज्ञानम् अत्र अस्माभिः क्रियते। तेन मन्दपरिध्यंशाः ये वर्तन्ते तेषां ज्ञानं भवति समपदान्ते विषमपदान्ते च। तर्हि समपदान्ते विषमपदान्ते च ये अंशाः मन्दपरिध्यंशाः भवन्ति तेषां ज्ञानम् अस्माभिः प्राप्तम्। अत्र समपदान्ते सूर्यादिग्रहाणां शीघ्रपरिध्यंशाः के वर्तन्ते तेषां
ज्ञानम् अत्र कुर्मः। अत्र समपदान्ते विषमपदान्ते वा सूर्यस्य मन्दपरिधंसा न भवन्ति सर्वादौ इति ध्यातव्यम्। यतो हि सूर्यचन्द्रयोः कृते केवल एकः एव संस्कारः, तर्हि सः संस्कारः अस्ति मन्दफलसंस्कारः, न तु शीघ्रफलसंस्कारः। केवल मन्दफलसंस्कारेण एव सूर्यचन्द्रयोः साधनं भवति। तदा होमस्य ये अंशाः भवन्ति ते अंशाः भवन्ति 2, 3, 5 पंचत्रिंशत् अधिक 200 अंशात्मकम्। तर्हि एतद् मानम् अस्ति समपदान्ते। समपदान्ते विषमपदान्ते किं मानं भवति? विषमपदान्ते भवति 2, 3, 2 द्वात्रिंशत् अंशाधिक 200। बुधस्य मानं किम् अस्ति? बुधस्य मानं वर्तते 70 अंशाः। अत्र समेषाम् अंशाः भवन्ति इति पूर्वमेव निर्देशः। मन्दपरिधेः ये अंशाः ते मन्दपरिध्यंशाः, अतः अंशात्मकं मानमेव प्रायः भवन्ति इति अत्र शब्दे एव प्रयुक्तः, अस्मिन् पदे एव प्रयुक्तः। अत्र 270 विषमपदान्ते भवति। अत्र पश्यन्तु, अत्र अन्तरमस्ति मित्राणि 2 अंशानां, परन्तु अत्र समपदान्ते यद् मानं भवति ततः अधिकं। परन्तु मन्दपरिध्यंशप्रसङ्गे तथा नास्ति। तत्र सूर्यस्य अपि 20 कलाधिकं, चन्द्रस्य अपि सूर्यस्य अपि 20 कला अधिकं, चन्द्रस्य अपि 20 कलाधिकं, भौमस्य 3 अंशाः अधिकाः, बुधस्य अंशद्वयम् अधिकं, जीवस्य अंशमेकः अधिकः, शुक्रस्य अंशमेकम् अधिकं, शनेः अपि अंश अधिकम्, एक अंश अधिकं भवति। सूर्यस्य अपि तथा। सूर्यस्य किमस्ति? अत्र सूर्यस्य चन्द्रयोः अभावः भवति शीघ्रपरिदंशानाम्। अत्र भौमस्य 35 अधिक 200 अंशाः, 32 अधिक 2 अंशाः, 32 अधिक 200 अंशाः अत्र भवन्ति विषमपदान्ते भौमस्य शीघ्रपरिदंशानां मानं। बुधस्य 70 अंशात्मकं समपदान्ते, 270 अंशाः विषमपदान्ते च भवति। अत्र किं कथं स्थातव्यं, कथम् उपस्थापितं? जीवस्य शुक्रस्य अपि अत्र एतावत् अंशाः अत्र शुक्रस्य अपि भवति। अत्र जीवस्य 260 अधिक 200 अंशाः भवन्ति समपदान्ते जीवस्य शीघ्रपरिदंशाः रूपेण। एवमेव 60 अधिक 200 अंशाः भवन्ति जीवस्य शीघ्रपरिदंशाः विषमपदान्ते। समपदान्ते यथा मानमस्ति तदपि ज्ञातव्यं, विषमपदान्ते यद् ज्ञानमस्ति तदपि ज्ञातव्यं। विषमपदान्ते यथा मानं भवति तत्र अधः लिखितं, समपदान्ते उपरि लिखितम्। अतः जीवस्य शीघ्रपरिदंशाः भवन्ति 260 अधिक 200, विषमपदान्ते जीवस्य शीघ्रपरिदंशाः भवन्ति 60 अधिक 200 अंशाः। एवमेव शुक्रस्य अपि यद् मानं वर्तते ओहो मया त्रुटि कृतः, तर्हि सकलनम् अत्र 133 भवति। एतावत् मानं प्रमाद अत्र अस्ति, प्रमादेन अत्र त्रुटि मया कृता। अत्र पश्यन्तु,
अत्र केवल पंचताराग्रहाणां मानानि अस्ति, अतः तेषां नामोल्लेखः एव अत्र मया कृतः। समपदान्ते विषमपदान्ते समपदान्ते विषमपदान्ते च शीघ्रपरिध्वंसाः। भौमस्य मानमस्ति 235, तर्हि विषमपदान्ते 232, बुधस्य 133, अत्र अस्ति 132, अत्र जीवस्य 70, अत्र 270, शुक्रस्य 262, जीवस्य 260, शनिग्रहस्य 39, अत्र 40 अंशाः। अत्र योग ओज युग्मान्तरम्, अत्र त्रयाणाम् अंशानाम् अन्तरमस्ति। त्रयः अंशाः यतोहि भौमस्य समपदान्ते द्वितीये चतुर्थे च पादे मानं द्वितीये चतुर्थे च पादे भौमस्य शीघ्रपरिध्वंसा भवन्ति 35+200, विषमपदान्ते मानं भवति 32+200, अनयोः अन्तं भवति त्रयाणाम् अंशानाम्। अत्र समपदान्ते 33+1 अंशात्मकम् अन्तरम्, अत्र विषमपदान्ते 32+1 अंशात्मकम् अन्तरम्। अस्तु सुधीश महोदय, अत्र अत्र अंश एकस्य अन्तरमस्ति, अत्र अंशात्मकम् अन्तरमस्ति, अत्र अंशात्मकम् अन्तमस्ति, अत्र अंश एकस्य अन्तरम्। अत्र पश्यन्तु, जीव शुक्रयोः दैत्यानां गुरोः देवानां गुरोः अनयोः मध्ये समानमेव अन्तरम्, ओज युग्मान्तरं समानम्, ओज युग्मान्तरं समानम्, अंशात्मकम्। तर्हि शनिग्रहस्य बुधियोः समानं भौमस्य त्रयः अंशाः, एते अंशाः ओज युग्मान्तरं भवति। अद्य स्पष्ट मंद परिध्यंशानां स्पष्ट शीघ्र परिध्यंशानां ज्ञानम् अत्र अस्माभिः क्रियते। तत्र एकवारं स्क्रीन्शॉट् स्वीकरोतु, तं स्वीकृत्य तत्र समूहे मा प्रेषयतु, यतोहि अत्र त्रुटि मया कृतः। यदि त्रुटिं प्रति यदि येषां दृष्टिः गच्छति तेषां मनसि कदाचित् सानुकूलव्यवहारं न गच्छति, अतः केवल यद् सत्यं यद् समीचीनं तदेव प्रेषणीयं, यतोहि कुसंस्कारः केवल व्यवहारद्वारा उत्पन्न अनवधानेन यत् कृतं तेन एव भवति। अतः एतस्य सम्यक् ज्ञानाय सम्यक् उपस्थापनाय ये विषयाः अत्र उपस्थापिताः ते वस्तुतः टेबल रूपेण सूर्यसिद्धान्ते अस्ति एव, परन्तु तत्र कदाचित् अस्माभिः तथा कृतं न वा तद् विषये शङ्का जाता। अतः
अहमेव करोमि यतो हि यथा यथा अहं चलामि तथा तथा भवन्तः अपि चलन्ति इति मम कृते आदेशः प्राप्तः, तेनैव अद्य मया उपस्थापितः। अत्र स्पष्ट मन्दपरिध्यंशाः कथं साध्यन्ते तत्सम्बन्धी चर्चा कुर्मः। अयि भो मित्राणि, सर्वादौ अत्र पश्यन्तु एकवारम्। ऐसा है कि ये जो बता रहे हैं मंद परिध्यंश और शीघ्र परिध्यंश, इसी के आधार पर मंद नीचोच वृत्त और मंद शीघ्र नीचोच वृत्त बनेगा। मंद नीचोच और शीघ्र नीचोच वृत्त के ज्ञान से बहुत सारे विषय बहुत सरल और सहज हो जाएंगे। इसीलिए इसका ज्ञान बहुत आवश्यक है। इसका ज्ञान प्राप्त करने के लिए हमें बहुत बहुत ज्यादा जटिल परिश्रम नहीं करना है। अब भगवान सूर्य ने मयासुर को ज्ञान बहुत तपस्या के बाद दिया, क्योंकि वह असुर था। उसकी प्रकृति आसुरी प्रकृति थी। परंतु हम पहले से ही सूर्य भगवान की आराधना में लगे हैं और भगवान सूर्य हम हमारे ऊपर कृपा बनाया है। पहले कृपा सुधीश जी के माध्यम से बन रही थी। आजकल कृपा जो है वह कृपा का स्वरूप बदला है। आजकल कृपा माधवन जी के माध्यम से बन रही है। और कमाल देखिए, सूर्य, ये पहली कक्षा है जिसमें सूर्य भी हैं और सूर्यांश भी हैं, और सूर्य और सूर्यांश दोनों ही इस कक्षा का आनंद ले रहे हैं। तो भगवान सूर्य बोले कि नहीं भाई, मयासुर ने जो ज्ञान प्राप्त किया उसमें हो सकता है कहीं कहीं लोगों को क्लेश लगे, तो सूर्य भगवान भी हमारे साथ बने हुए हैं और वो हमको मध्य मध्य में संकेत करते हैं। अब एक बार फिर इसका प्रयोग देखते हैं, कैसे इसका प्रयोग हम करते हैं। कथम मंद परिध्यंशानां स्पष्टा स्थिति अस्माभिः ज्ञायते, कथम शीघ्र परिध्यंशानां स्पष्टा गति अस्माभिः प्राप्यते। अत्र पश्यामः। भवन्तः कुर्वन्तु यतो हि एतस्य उदाहरणं गृहे गत्वा स्वयमेव कुर्वन्तु। केवल श्लोकस्य अर्थं स्पष्टयामि। ओज युग्मांतर गुणा भुजज्या तिज्य यो धृता युग्मवृत्ते धरणम। यदि समपदान्ते यदि अस्ति तदा धनम क्रियते, तत्पश्चात ऋणम क्रियते। यदि ओज युग्मे ओज ओज पदान्ते यदि अस्ति आदौ ऋणम तदा धनम क्रियते। स्पष्ट परिध्यंशानां ज्ञानाय शीघ्र परिध्यंशानां ज्ञानमपि मंद परिध्यंशानां ज्ञानमपि अत्र तद्वत् एव कर्तव्यम्। यदि मंद परिध्यंशाः यत्र साध्यन्ते तत्र मंद परिध्यंशाः ये वर्तन्ते सूर्यादिग्रहाणां तेव ग्रहीतव्या। तयोः अन्तरं सम विषम पदान्ते यद् वर्तन्ते तस्यैव अत्र ज्ञानम् अत्र अस्माभिः प्राप्यते। अन्यथा क्लेशः अनुभूयमानमस्ति मित्राणि। यथा शास्त्रे लिख्यते तद्वतेव अनुचरणीयम्। तेन एव शास्त्रस्य प्रासंगिकता भवति, तेन एव अस्माकम् उपरि उपकारः। अस्तु, अत्रैव विरम्यते। श्वः गृहे गत्वा श्वः एतस्य समाधानम् अन्वेषयन्तु। ओ
सहना भवतु सहनौ भुनक्तु सह वीर्यं कर्वावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। श्वः मिलामः।